नमो नमः। नवमी कक्षायाः मणिका इति संस्कृतपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं द्वितीयं पाठं पठामः। पाठस्य नाम अस्ति अविवेकः परमापदां पदम्। अस्मिन् भागे अस्य पाठस्य सविवरणं वाचनं कुर्मः। मित्राणि पश्यन्तु, अत्र एकं चित्रम् अस्ति। चित्रे किं किम् अस्ति? एकः बालः अस्ति। सः किं करोति? सः शयनं करोति। तस्य पार्श्वे एकः कृष्णसर्पः अस्ति। एकः लघुः पशुः अपि अस्ति। कः सः पशुः? जानन्ति वा? सः नकुलः। नकुलः कस्य शत्रुः भवति? नकुलः सर्पस्य शत्रुः भवति। पश्यन्तु, अत्र सर्पः बालं पश्यति, नकुलः सर्पं पश्यति। अग्रे किं भवति इति कथां पठित्वा वयं ज्ञास्यामः। आदौ पाठस्य वाचनं करोमि, अवधानेन शृण्वन्तु। द्वितीयः पाठः अविवेकः परमापदां पदम्। अस्ति उज्जयिन्यां माधवः नाम विप्रः। एकदा तस्य भार्या स्वबालापत्यस्य रक्षार्थं तम् अवस्थाप्य स्नातुं गता। अथ ब्राह्मणः राज्ञा श्राद्धार्थं निमन्त्रितः। ब्राह्मणः सहजदारिद्र्यात् अचिन्तयत्, यदि सत्वरं न गच्छामि तदा अन्यः कश्चित् श्राद्धार्थं वृतः भवेत्। यतः आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः क्षिप्रमक्रियमाणस्य कालः पिबति तद्रसम्। किन्तु बालस्य अत्र रक्षकः नास्ति। तत् किं करोमि? भवतु, चिरकालपालितम् इमं पुत्रनिर्विशेषं नकुलं बालरक्षायां व्यवस्थाप्य गच्छामि। तथा कृत्वा गतः। ततस्तेन नकुलेन बालसमीपम् उपसर्पन् कृष्णसर्पः दृष्टः। स तं व्यापाद्य खण्डशः कृतवान्। अत्रान्तरे ब्राह्मणोऽपि श्राद्धं गृहीत्वा गृहम् उपावृत्तः। ब्राह्मणं दृष्ट्वा नकुलः रक्तविलिप्तमुखपादः तस्य चरणयोः अलुठत्। विप्रः तथाविधं तं दृष्ट्वा बालकोनेन खादितः इति अवधार्य कोपात् नकुलं व्यापादितवान्। अनन्तरं यावत् उपसृत्य अपत्यं पश्यति तावत् बालकः सुस्थः, सर्पश्च व्यापादितः तिष्ठति। ततः तम् उपकारकं नकुलं मृतं निरीक्ष्य आत्मानं मुषितं मन्यमानः ब्राह्मणः परं विषादम् अगच्छत्। अत उच्यते, सहसा विदधीतनक्रियाम् अविवेकः परमापदां पदम् वृणते हि विमृश्यकारिणं गुणलुब्धा स्वयमेव सम्पदः। अधुना पाठस्य प्रतिवाक्यं विवरणं करोमि। अत्र प्रथमं वाक्यम् अस्ति, अस्ति उज्जयिन्यां माधवः नाम विप्रः। अस्ति, कः अस्ति? माधवः अस्ति। माधवः कः अस्ति? माधवः विप्रः अस्ति। विप्रः अर्थात् ब्राह्मणः, यः वेदाध्ययनं कृतवान्। माधवः नाम विप्रः कुत्र अस्ति? माधवः नाम विप्रः उज्जयिन्याम् अस्ति। उज्जयिन्याम् अर्थात् उज्जयिनी नगरे, एट् उज्जैन्, उज्जैन् में एकं नगरम् आसीत्, तस्य नाम उज्जयिनी इति। तत्र एकः विप्रः आसीत्। विप्रस्य नाम माधवः। तत्र द्वितीयं वाक्यम् अस्ति
एकदा तस्य भार्या स्वबालापत्यस्य रक्षार्थं तम् अवस्थाप्य स्नातुं गता। पश्यन्तु, अस्मिन् वाक्ये क्रियापदं किमस्ति? अस्मिन् वाक्ये क्रियापदं गता इति अस्ति। गता इत्युक्ते गतवती इति। एकदा इत्युक्ते एकस्मिन् समये, एक समय, वन डे। का गता? तस्य भार्या गता। भार्या इत्युक्ते पत्नी। विप्रस्य भार्या किमर्थं गता? विप्रस्य भार्या स्नातुं गता। स्नातुं अर्थात स्नानं कर्तुं, नहाने के लिए, फॉर बाथ। सा किं कृत्वा स्नातुं गता? तम् अवस्थाप्य स्नातुं गता। तम् इत्युक्ते स्वपतिम्, अवस्थाप्य इत्युक्ते नियोज्य, लगाकर। सा कस्य रक्षार्थं विप्रम् अवस्थाप्य गता? स्वबालापत्यस्य रक्षार्थं विप्रम् अवस्थाप्य गता। स्वबाला अपत्यस्य इत्युक्ते स्वकीय शिशुपुत्रस्य। माधवस्य एका भार्या आसीत्। तयोः एकः पुत्रः आसीत्। सा स्नानार्थं गन्तुम् इच्छति स्म। यदा अहं स्नानार्थं गच्छामि तदा पुत्रस्य रक्षां कः करिष्यति इति चिन्तितवती। सा पतिम् उक्तवती, भवान् पुत्रस्य रक्षणं करोतु, अहं स्नानं कृत्वा आगच्छामि इति। तथा कृत्वा सा स्नानं कर्तुं गतवती। तदनन्तरं किमभवत्? अथ ब्राह्मणः राज्ञा श्राद्धार्थं निमन्त्रितः। वाक्यं दृष्ट्वा वदन्तु। अथ इति पदस्य कः अर्थः? अथ इति पदस्य बहवः अर्थाः भवन्ति, यथा आरम्भः, अधुना, तदनन्तरम् इत्यादि। अत्र तदनन्तरम् इत्यस्मिन् अर्थे अथ शब्दः प्रयुक्तः। कः निमन्त्रितः? ब्राह्मणः निमन्त्रितः। निमन्त्रितः इत्युक्ते आहूतः, इन्वैटेड्, बुलाया गया। केन निमन्त्रितः? राज्ञा निमन्त्रितः। राज्ञा इत्युक्ते राज्ञः द्वारा, राजा के द्वारा, बै द किङ्ग्। किमर्थं निमन्त्रितः? श्राद्धार्थं निमन्त्रितः। श्राद्धार्थम इत्युक्ते श्राद्धं कर्तुं, श्राद्ध करने के लिए। श्राद्धम इत्युक्ते मृतबन्धूनां कृते श्रद्धया समर्पणम्। ब्राह्मणस्य पत्नी बालस्य शयनं कारयित्वा स्नातुं गतवती। ब्राह्मणः पुत्रस्य रक्षणं करोति स्म। तदा राजा ब्राह्मणं श्राद्धार्थम् आहूतवान्। तदा ब्राह्मणः किं कृतवान् इति पश्यामः। ब्राह्मणः सहजदारिद्र्यात् अचिन्तयत्, यदि सत्वरं न गच्छामि तदा अन्यः कश्चित् श्राद्धार्थं वृतः भवेत्। पश्यन्तु, अत्र वाक्यद्वयम् अस्ति। ब्राह्मणः सहजदारिद्र्यात् अचिन्तयत् इत्येकम्, यदि सत्वरं न गच्छामि तदा अन्यः कश्चित् श्राद्धार्थं वृतः भवेत् इति द्वितीयम्। प्रथमे वाक्ये क्रियापदं किमस्ति? अचिन्तयत् इति क्रियापदम् अस्ति। कः अचिन्तयत्? ब्राह्मणः अचिन्तयत्। कस्मात् कारणात् अचिन्तयत्? सहजदारिद्र्यात् अचिन्तयत्। सहजदारिद्र्यात् इत्युक्ते स्वभावतः दारिद्र्यकारणात्। ब्राह्मणः किमचिन्तयत्? यदि सत्वरं न गच्छामि तदा अन्यः कश्चित् श्राद्धार्थं वृतः भवेत् इति अचिन्तयत्। सत्वरम् इत्युक्ते त्वरया सहितं सत्वरम्। अस्य अर्थः झटिति अथवा शीघ्रम् इति भवति। वृतः इत्युक्ते चितः, चूजन् इत्यर्थः। वृतः भवेत् इत्युक्ते वुड् बि चूजन् इत्यर्थः। माधवः बाल्यात् निर्धनः आसीत्। तस्य कृते धनस्य बहु आवश्यकता आसीत्।
तस्मात् कारणात् सः चिन्तितवान्, श्राद्धार्थं गच्छामि चेत् राजा बहुधनं दद्यात्, यदि झटिति न गच्छामि तर्हि राजा अन्यं ब्राह्मणम् आह्वयेत्, तदा अन्यः ब्राह्मणः गच्छेत्, सर्वं धनं सः प्राप्नुयात्। कः वृतः भवेत्? अन्यः ब्राह्मणः वृतः भवेत्। अतः माधवः झटिति राजभवनं गन्तव्यम् इति चिन्तयति। यत् कार्यं करणीयं तत् शीघ्रमेव करणीयम्, अन्यथा नष्टं सम्भवति। एतस्मिन् विषये सः एकं सुभाषितं स्मरति, यतः आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः क्षिप्रमक्रियमाणस्य कालः पिबति तद्रसम्। अत्र पदविभागः एवमस्ति, आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः क्षिप्रम् अक्रियमाणस्य कालः पिबति तद्रसम्। अस्मिन् श्लोके क्रियापदं किम्? अस्मिन् श्लोके पिबति इति क्रियापदम् अस्ति। कः पिबति? कालः पिबति। कालः किं पिबति? कालः रसं पिबति। रसः इत्युक्ते सारः अथवा महत्त्वम्। कालः कस्य रसं पिबति? कालः कर्मणः रसं पिबति। कालः कीदृशस्य कर्मणः रसं पिबति? कालः क्षिप्रमक्रियमाणस्य कर्मणः रसं पिबति। क्षिप्रमक्रियमाणस्य इत्यस्य कः अर्थः? क्षिप्रमक्रियमाणस्य इत्यत्र पदद्वयम् अस्ति, क्षिप्रम् अक्रियमाणस्य इति। यत् कार्यं शीघ्रं न क्रियते तस्य इत्यर्थः। कालः कस्य कस्य कर्मणः रसं पिबति? कालः आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः रसं पिबति। अधुना अन्वयं लिखामः। क्षिप्रम् अक्रियमाणस्य आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः तं रसं कालः पिबति। पद्यस्य आशयः: यत् कार्यं करणीयं तत् शीघ्रमेव करणीयं, विलम्बः न करणीयः। कालः अतीव बलवान् अस्ति। वस्तूनां स्वीकरणं, वस्तूनां दानं, स्वकर्तव्यस्य पालनं च सुसमये झटिति करणीयम्। यदि शीघ्रं न कुर्मः तर्हि तत् स्वीकरणं, तत् दानं, तत् कर्तव्यं च नष्टं भवति। अर्थात् तस्य कार्यस्य महत्त्वं नश्यति। यतः इत्युक्ते यस्मात् कारणात् इति। पश्यन्तु, अत्र आदानस्य प्रदानस्य कर्तव्यस्य कर्मणः अक्रियमाणस्य इत्येतानि पदानि षष्ठीविभक्तेः एकवचनरूपाणि सन्ति। आदानम् इत्युक्ते स्वीकरणं, प्रदानम् इत्युक्ते दानं, क्षिप्रम् अर्थात् शीघ्रं, झटिति जल्दी, सून्। अक्रियमाणस्य इत्युक्ते शीघ्रं न क्रियमाणस्य, आङ्ग्ले ईसेन्स् इति भवति। रसः इत्युक्ते सारः। श्राद्धार्थं गमनसमये ब्राह्मणः चिन्तयति, किन्तु बालस्य अत्र रक्षकः नास्ति, तत् किं करोमि? अत्र इत्युक्ते गृहे। अत्र कः नास्ति? अत्र रक्षकः नास्ति। अत्र कस्य रक्षकः नास्ति? अत्र बालस्य रक्षकः नास्ति। तत् किं करोमि? अर्थात् बालस्य रक्षणार्थं किं करोमि इत्यर्थः। पश्यन्तु, विप्रः चिन्तयति, भार्या तु स्नातुं गतवती, अहमपि श्राद्धार्थं गमिष्यामि। यदि अहं गच्छामि तर्हि बालकस्य रक्षणं कः करिष्यति? बालस्य रक्षणार्थं का व्यवस्था करणीया? एवं विचिन्त्य ब्राह्मणः
किं निश्चयं करोति इति पश्यामः। भवतु चिरकालपालितम् इमं पुत्रनिर्विशेषं नकुलं बालरक्षायां व्यवस्थाप्य गच्छामि। तथा कृत्वा गतः। किं कृत्वा गच्छामि? व्यवस्थाप्य गच्छामि। व्यवस्थाप्य इत्युक्ते नियोज्य। कं व्यवस्थाप्य गच्छामि? नकुलं व्यवस्थाप्य गच्छामि। नकुलं कुत्र व्यवस्थाप्य गच्छामि? नकुलं बालरक्षायां व्यवस्थाप्य गच्छामि। कीदृशं नकुलं बालरक्षायां व्यवस्थाप्य गच्छामि? चिरकालपालितं पुत्रनिर्विशेषं नकुलं बालरक्षायां व्यवस्थाप्य गच्छामि। चिरकालपालितम् इत्युक्ते बहोः कालात् पालितं नकुलम्। तथा कृत्वा गतः अर्थात् सः नकुलं बालरक्षाकार्ये व्यवस्थाप्य गतवान् इत्यर्थः। पुत्रनिर्विशेषं निर्विशेषः इत्युक्ते तुल्यः अथवा समानः। पुत्रनिर्विशेषः इत्युक्ते पुत्रसमानः। पश्यन्तु अत्र चिरकालपालितम् इमं पुत्रनिर्विशेषम् इति नकुलम् इति पदस्य विशेषणानि सन्ति। एतानि सर्वाणि पदानि पुंलिङ्गे द्वितीया विभक्तौ एकवचने सन्ति। इमम् इदम् इति मकारान्त सर्वनामशब्दस्य पुंलिङ्गरूपम् अस्ति। द्वितीया विभक्तेः एकवचनम् अर्थात् एनम्, इसको, दिस् इत्यर्थः। ब्राह्मणः श्राद्धार्थं गमनसमये चिन्तयन् अस्ति। भार्या तु स्नातुं गतवती। अहमपि श्राद्धार्थं गमिष्यामि। तर्हि पुत्रस्य रक्षां कः करिष्यति? मम समीपे एकः नकुलः अस्ति। बहुकालात् तम् अहं पालितवान्। सः पुत्रसदृशः एव अस्ति। सः मम बालकस्य रक्षणं कुर्यात्। स्वपुत्रस्य रक्षार्थं नकुलं व्यवस्थापयामि। नकुलः मम पुत्रस्य रक्षां करिष्यति। एवं चिन्तयित्वा सः निर्गतः। यदा सः निर्गतः तदा किमभवत् इति पश्यामः। ततस्तेन नकुलेन बालसमीपम् उपसर्पन् कृष्णसर्पः दृष्टः। ततस्तेन इत्यत्र ततः तेन इति पदद्वयम् अस्ति। अत्र विसर्गसन्धिः अस्ति। ततः इत्यत्र यः विसर्गः अस्ति तस्य सकारः भवति। संयोगेन ततस्तेन इति भवति। ततः इति अव्ययपदम्। ततः इत्युक्ते तदनन्तरं। कः दृष्टः? कृष्णसर्पः दृष्टः। दृष्टः अर्थात् देखा गया, सीन् इति भवति। केन कृष्णसर्पः दृष्टः? नकुलेन कृष्णसर्पः दृष्टः। नकुलेन कुत्र कृष्णसर्पः दृष्टः? नकुलेन बालसमीपं कृष्णसर्पः दृष्टः। कृष्णसर्पः किं कुर्वन् अस्ति? बालसमीपम् उपसर्पन् अस्ति। उपसर्पन् इत्युक्ते रेङ्गते हुये। ब्राह्मणस्य गमनानन्तरं नकुलः बालकस्य समीपे उपविष्टवान्। सः बालकस्य रक्षणं करोति स्म। तदा सः एकं कृष्णसर्पं दृष्टवान्। सः सर्पः बालकस्य समीपे गच्छति स्म। नकुलः चिन्तितवान् यत् सर्पः आगत्य बालकं मारयेत्। अहं बालकस्य रक्षणं करोमि इति। सः किं कृतवान्? स तं व्यापाद्य खण्डशः कृतवान्। सः अर्थात् नकुलः तम् इत्युक्ते कृष्णसर्पं। सः नकुलः तं कृष्णसर्पं व्यापाद्य खण्डशः कृतवान्। व्यापाद्य इत्यस्य अर्थः मारयित्वा अथवा संहारं कृत्वा इति भवति। खण्डशः इत्युक्ते खण्डं खण्डं कृत्वा। कः सर्पं व्यापाद्य खण्डशः कृतवान्? नकुलः सर्पं व्यापाद्य खण्डशः कृतवान्।
सः तं व्यापाद्य किं कृतवान्? सः तं व्यापाद्य खण्डशः कृतवान्। सतम् इत्यत्र सन्धिः अस्ति। सः तम् इति सन्धिविच्छेदः। अत्र सः इति पदस्य अग्रे ता इति व्यञ्जनम् अस्ति। अतः विसर्गस्य लोपः भवति। अत्र विसर्गसन्धिः अस्ति। एकः सर्पः बालकस्य समीपम् आगच्छति स्म। नकुलः तं सर्पं दृष्टवान्। सः नकुलः तं कृष्णसर्पं मारयित्वा खण्डशः कृतवान्। अग्रिमं पाठ्यांशं पश्यन्तु। अत्रान्तरे ब्राह्मणोऽपि श्राद्धं गृहीत्वा गृहम् उपावृत्तः। अत्रान्तरे इत्यत्र सन्धिविच्छेदः कथम्? अत्र अन्तरे इति। अत्र कः सन्धिः? अत्र दीर्घसन्धिः अस्ति किल? अत्रान्तरे इत्यस्य कः अर्थः? अत्रान्तरे इत्युक्ते एतन्मध्ये अथवा अस्मिन् समये। अर्थात् यदा नकुलः सर्पं खण्डं खण्डं कृत्वा मारितवान् तस्मिन् समये एव इत्यर्थः। ब्राह्मणोऽपि इत्यत्र पदद्वयम् अस्ति। ब्राह्मणः अपि उभयोः सन्धिः क्रियते चेत् ब्राह्मणोऽपि इति सन्धियुक्तं पदं भवति। एतत् चिह्नम् अवग्रहचिह्नम् इति उच्यते। उपावृत्तः इत्युक्ते आगतः। कः गृहम् उपावृत्तः? ब्राह्मणः गृहम् उपावृत्तः। ब्राह्मणः किं गृहीत्वा गृहम् उपावृत्तः? ब्राह्मणः श्राद्धं गृहीत्वा गृहम् उपावृत्तः। अग्रिमवाक्यं पश्यन्तु। ब्राह्मणं दृष्ट्वा नकुलः रक्तविलिप्तमुखपादः तस्य चरणयोः अलुठत्। अस्मिन् वाक्ये क्रियापदं किमस्ति? अस्मिन् वाक्ये क्रियापदम् अलुठत् इति अस्ति। अलुठत् इत्युक्ते लोट्पोट् हुआ। कः अलुठत्? नकुलः अलुठत्। कीदृशः नकुलः अलुठत्? रक्तविलिप्तमुखपादः नकुलः अलुठत्। रक्तविलिप्तमुखपादः अर्थात् रक्तेन रञ्जितमुखं पादौ च यस्य सः रक्तविलिप्तमुखपादः भवति। जिसके मुंह और पांव खून से सने हो। रक्तविलिप्तमुखपादः नकुलः कुत्र अलुठत्? रक्तविलिप्तमुखपादः नकुलः ब्राह्मणस्य चरणयोः अलुठत्। नकुलः सर्पं खण्डं खण्डं कृत्वा मारितवान्। तस्य मुखपादादिषु रक्तं संलग्नम् आसीत्। तस्मिन् समये एव ब्राह्मणः श्राद्धं स्वीकृत्य गृहं प्रत्यागतवान्। तदा नकुलः ब्राह्मणं दृष्टवान्। सः ब्राह्मणस्य चरणयोः लोठनम् अकरोत्। नकुलः सर्पं मारितवान्। तदा तस्य मुखे पादयोः च रक्तस्य लेपनम् अभवत्। अर्थात् मुखं पादौ च रक्तेन लिप्तानि आसन्। अतः नकुलः अधुना रक्तविलिप्तमुखपादः अस्ति। अत्र विलिप्तमुखपादः इति नकुलस्य विशेषणम् अस्ति। अलुठत् इति लुट् धातोः लङ्लकारस्य प्रथमपुरुषस्य एकवचनम्। नकुलस्य मुखे पादयोः च रक्तम् आसीत्। तदा विप्रः किं कृतवान् इति पश्यामः। विप्रः तथाविधं तं दृष्ट्वा बालकोनेन खादितः इति अवधार्य कोपात् नकुलं व्यापादितवान्। तथाविधम् इत्युक्ते तादृशम् इत्यर्थः। अस्मिन् वाक्ये व्यापादितवान् इति क्रियापदम् अस्ति। व्यापादितवान् इत्युक्ते मारितवान्। कः व्यापादितवान्? विप्रः व्यापादितवान्। विप्रः कं व्यापादितवान्? विप्रः नकुलं व्यापादितवान्। अवधार्य इत्युक्ते चिन्तयित्वा। विप्रः किम् अवधार्य नकुलं व्यापादितवान्?
बालकोनेन खादितः इति अवधार्य नकुलं व्यापादितवान्। बालकोनेन इत्यत्र पदद्वयम् अस्ति। बालकः अनेन इति। बालकोनेन खादितः इत्युक्ते एषः बालकं खादितवान्। विप्रः यदा नकुलस्य मुखे पादयोः च रक्तं दृष्टवान् तदा सः चिन्तितवान् यत् अस्य मुखे रक्तम् अस्ति इति। अतः नकुलः बालकं खादितवान् स्यात् इति। विप्रस्य महान् कोपः उत्पन्नः। सः कोपात् नकुलं मारितवान् इति। सः नकुलं मारयित्वा किं कृतवान् इति पश्यामः। अनन्तरं यावत् उपसृत्य अपत्यं पश्यति तावत् बालकः सुस्थः सर्पस्य व्यापादितः तिष्ठति। अनन्तरं ततः परम् उपसृत्य इत्युक्ते समीपं गत्वा, अपत्यम् इत्युक्ते पुत्रम्, अपत्यम् अपत्य इति अकारान्त नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम्। कः अपत्यं पश्यति? विप्रः अपत्यं पश्यति। बालकः कीदृशः अस्ति? बालकः सुस्थः अस्ति। सुस्थः इत्युक्ते कुशली। सर्पः कीदृशः अस्ति? सर्पः व्यापादितः अस्ति। व्यापादितः इत्युक्ते मारितः, किल्ड् इति। नकुलं मारयित्वा विप्रः गृहं प्रविशति। तदा सः तत्र पश्यति यत् तस्य पुत्रः सुखेन शयानः कुशली च आसीत्। बालकस्य समीपम् एकः सर्पः मृतः आसीत्। अन्तिमवाक्यम् अस्ति, ततः तम् उपकारकं नकुलं मृतं निरीक्ष्य आत्मानं मुषितं मन्यमानः ब्राह्मणः परं विषादम् अगच्छत्। अत्र विषादम् अगच्छत् इति अस्ति। अस्य अर्थः भवति दुःखितः अभवत् अथवा दुःखं प्राप्तवान् इत्यर्थः। परम् इत्युक्ते अत्यन्तम्, अत्यधिकम्। कः परं विषादम् अगच्छत्? ब्राह्मणः परं विषादम् अगच्छत्। किं मन्यमानः ब्राह्मणः परं विषादम् अगच्छत्? आत्मानं मुषितं मन्यमानः ब्राह्मणः परं विषादम् अगच्छत्। अत्र आत्मानं मुषितं मन्यमानः इत्युक्ते स्वयं वंचितं मन्यमानः, अपने आप को लुटा हुआ मानता हुआ। निरीक्ष्य इत्युक्ते दृष्ट्वा, देखकर, टु लुक्। तम् उपकारकं नकुलं मृतम् इति चत्वारि पदानि अपि पुंलिङ्गे द्वितीया विभक्ते एकवचने सन्ति। तम् उपकारकं मृतम् इति नकुलम् इति पदस्य विशेषणानि सन्ति। आत्मन् इति नकारान्त पुंलिङ्गशब्दस्य द्वितीया विभक्तौ एकवचने आत्मानम् इति रूपं भवति। आत्मानम् इत्युक्ते स्वयं। मुषिता इति अकारान्त पुंलिङ्गशब्दस्य द्वितीया विभक्तौ एकवचने मुषितम् इति रूपं भवति। मुषितम् इत्युक्ते वञ्चितं। मन्यमाना इति अकारान्त पुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचने मन्यमानः इति रूपं भवति। परम् इत्युक्ते अत्यधिकम् इति। एतद् विषादम् इति पदस्य विशेषणम् अस्ति। विषादम् इति दुःखम्। नकुलः वस्तुतः बालस्य रक्षणं कृतवान् आसीत्, परन्तु विप्रः तं मारितवान्। अत्र अविवेकः एव कारणम्। सः सम्यक् चिन्तनं विचारं च न कृतवान्, झटिति निर्णयं स्वीकृतवान्। अतः एवं दुर्घटना अभवत्। अतः कथायाः नीतिरूपेण एषः श्लोकः अस्ति। अत उच्यते सहसा विदधीत न क्रियाम् अविवेकः परमापदां पदम्
वृणते हि विमृश्यकारिणं गुणलुब्धा स्वयमेव सम्पदः। श्लोकस्य प्रथमपङ्क्तौ क्रियापदं किमस्ति? विदधीता इति क्रियापदम् अस्ति। विदधीता इत्यस्य कः अर्थः? विदधीता इत्यस्य कुर्वीता इत्यर्थः भवति। किं न विदधीता? सहसा क्रियां न विदधीता। सहसा इत्यस्य झटिति इत्यर्थः भवति। किमर्थम् इति अग्रिमपङ्क्तौ उच्यते। द्वितीया पङ्क्तौ अविवेकः परमापदां पदम् इत्यस्ति। पदम् इत्युक्ते स्थानम्। अविवेकः केषां स्थानम् अस्ति? अविवेकः आपदां स्थानम् अस्ति। अविवेकः आपदां परं पदम्, अर्थात् अविवेकः दुर्घटनानां कृते बहु बृहत् कारणम् अस्ति इति। अग्रे तृतीयचतुर्थपादयोः किमस्ति इति पश्यामः। विचारं कृत्वा कार्यं करोति चेत् कः लाभः इति विवरणम् अत्र अस्ति। वृणते हि विमृश्यकारिणं। तृतीये पादे क्रियापदं किमस्ति? वृणते इति क्रियापदम् अस्ति। वृणते इत्यस्य कः अर्थः? वृणते इत्यस्य वरणं कुर्वन्ति अथवा इच्छन्ति इत्यर्थः। काः वृणते? सम्पदः वृणते। सम्पत् इत्यस्य बहुवचनं सम्पदः। सम्पदः कीदृश्यः भवन्ति? सम्पदः गुणलुब्धाः भवन्ति। गुणलुब्धाः इत्युक्ते गुणेन आकृष्टाः इति। अर्थात् यत्र गुणाः सन्ति तत्र सम्पदः गच्छन्ति। गुणलुब्धाः सम्पदः कं वृणते? गुणलुब्धाः सम्पदः विमृश्यकारिणं वृणते। विमृश्यकारी इत्यस्य कः अर्थः? यः विचारं कृत्वा कार्यं करोति सः विमृश्यकारी भवति। अस्मिन् श्लोके त्रीणि वाक्यानि सन्ति। सहसा क्रियां न विदधीता, अविवेकः आपदां परं पदं भवति, गुणलुब्धाः सम्पदः स्वयमेव विमृश्यकारिणं वृणते। वाक्यत्रयस्यापि तात्पर्यम् अस्ति। झटिति अविचार्य कार्यं न कुर्यात्, यतोहि अविवेकः आपदां परं पदं भवति। गुणेच्छुकाः सम्पदः स्वयमेव विमृश्यकारिणम्, अर्थात् यः विचार्य कार्यं करोति तं प्रति गच्छन्ति। ये अविचार्य कार्यं कुर्वन्ति तेषां समीपे सम्पत् न तिष्ठति, ते नाशं प्राप्नुवन्ति। अस्माभिः अकस्मात् अविचिन्त्य एव कार्यं न कर्तव्यम्। अविचिन्त्य यः कार्यं करोति सः विवेकशून्यः भवति। अविवेकः च आपदां सोपानं भवति। यः बुद्ध्या विचिन्त्य कार्यं करोति तस्य समीपे सम्पदः स्वयमेव आगच्छन्ति। अस्यां कथायां विप्रः निर्णयं सम्यक् न कृतवान्। सः अविवेकेन अविचार्य च झटिति निर्णयं कृतवान्। यदा नकुलस्य मुखे रक्तं दृष्टवान् तदा सः अविचिन्त्य एव नकुलं मारितवान्। यदि किञ्चित् कालं सम्यक् विचारं कृत्वा निर्णयम् अकरिष्यत् तर्हि नकुलस्य जीवनं रक्षितम् अभविष्यत्। तथा ब्राह्मणस्य जीवने अपि विषादं न आगमिष्यत्। पाठस्य नीतिः एवमस्ति। अस्माभिः किमपि कार्यं करणीयं चेत् तत् कार्यं विचिन्त्य करणीयं। कोपः न करणीयः। यः कार्यम् अविचिन्त्य करोति सः विवेकहीनः भवति, सर्वदा दुःखी च भवति। यः विवेकेन बुद्ध्या च विचिन्त्य कार्यं करोति तस्य सविधे सर्वाः सम्पत्तयः गुणाः च स्वयमेव आगच्छन्ति। यत्र गुणः भवति तत्र सम्पदः भवन्ति। सम्पदः गुणान् इच्छन्ति। मित्राणि, यद्दृष्टं तदेव सत्यम् इति अस्माभिः न चिन्तनीयम्।
पूर्वं विचारः करणीयः, तदनन्तरं निर्णयः स्वीकर्तव्यः। एतावता वयम् अविवेकः परमापदां पदम् इति पाठं पठितवन्तः। अस्य पाठस्य अभ्यासम् अग्रिमे पाठे पठामः। धन्यवादः।